श्रीमद् वाल्मीकि रामायणं बालकाण्डं त्रयोविंशः सर्गः विश्वामित्रस्य रामलक्ष्मणाभ्यां संवादः कामाश्रमकथनं नानाविधकथालाभश्च प्रभातायान्तु शर्वर्यां विश्वामित्रो महामुनिः अभ्यभाषत काकुत्स्थौ शयानौ पर्णसंस्तरे कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम् तस्य शेः परमोदारं वच श्रुत्वा नरोत्तमौ स्नात्वा कृतोदकौ वीरौ जेपतुः परमं जपं कृताग्निः कौप महावीर्यौ विश्वामित्रं तपोधनम् अभिवाद्याति संहृष्टौ रामानायाभितस्ततुः तौ प्रयान्तौ महावीर्यौ दिव्यां त्रिपतघां नदीं ददृशते ततस्तस्सरैवा संगमे शुभे तत्राश्रमपदं पुण्यम् ऋषीणां भावितान्मनां बहुवर्षसहस्राणि तप्यतां परमं तपः तं दृष्ट्वा परमप्रीतौ राघवौ पुण्यमाश्रमम् ऊचतुस्तं महात्मानं विश्वामित्रमिदं वचः कस्यायमाश्रमः पुण्यः को न्यव कोऽन्वस्मिन् वसते पुमान् भगवत् श्रोतुमिच्छावः परं कौतूहलं हिनौ तयोस्तद्वचनं श्रुत्वा प्रहस्य मुनिपुङ्गवः अब्रवीच्छूयतां ना राम यस्यायं पूर्व आश्रमः कन्दर्पो मूर्तिमानासीत् काम इत्युच्यते बुधैः तपस्यन्तमिहस्थाणुं नियमेन समाहितं कृतोद्वाहं तु वे देवेशं गच्छन्तं समरुद्गनं दर्शयामास दुर्मेधा दुष्कृतश्च महात्मनाम् अवध्यातश्च रुद्रेण चक्षुषा रघुनन्दन व्यशीर्यन्त शरीरात् स्वात् सर्वगात्राणि दुर्मतेः तत्र गात्रं हतं तस्य निर्दग्धस्य महात्मनः अशरीरः कृतः कामः क्रोधात् देवेन्द्रेणः अनङ्ग इति विख्यातस्तदा प्रभृति राघव सचाङ्ग विषयः श्रीमान् यत्राङ्गं समुमोचः तस्यायमाश्रमः पुण्यस्तस्येमे पुनयः पुरा शिष्या धर्मपरा वीर तेषां पापं न विद्यते इहाह रजनीं राम वसेम शुभदर्शन पुण्ययो सरितो मध्ये अश्वस्तरिष्यामहे वयम् अभिगच्छामहे सर्वे शुचयः पुण्यमाश्रमम् इह वासः परोऽस्माकं सुखं वत्स्यामहे निशाम् स्नाताश्च कृतजप्याश्च हुतहव्या नरोत्तम तेषां संवदतां तत्र तपोदीर्घेण चक्षुषा विज्ञाय परमप्रीता मुनयो हर्षमागमन् अद्यं पाद्यं तथातिथ्यं निवेद्य कुशिकात्मजे रामलक्ष्मणयोः पश्चात् अकुर्वन्नतिथि क्रियां सत्कारं समनुप्राप्य कथाभिराभिरञ्जयन् यतार्हमजयन् संध्यां मृषयस्ते समाहिताः तत्र वासिभिरार्नीता मुनिभिः सुव्रतैः सह न्यवसत्य सुखं तत्र कामाश्रामपदे तथा कथाभिराभि
रामाभिरभिरामौ नृपात्मजौ रमयामास धर्मात्मा कौशिको मुनिपुङ्गवः इत्याश्रये श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे त्रयोविंशः सर्गः।